ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿಃ ಓಂ. ಯೋಗೇನ ಚಿತ್ತಸ್ಯ ಪದೇನ ವಾಚಾ ಮಲಂ ಶರೀರಸ್ಯ ಚ ವೈದ್ಯಕೇನ ಯೋಪಾಕರೋತ್ತಂ ಪ್ರವರಂ ಮುನೀನಾಂ ಪತಂಜಲಿಂ ಪ್ರಾಂಜಲಿರಾನತೋಸ್ಮಿ. ಆಬಾಹುಪುರುಷಾಕಾರಂ ಶಂಖಚಕ್ರಾಸಿಧಾರಿಣಂ ಸಹಸ್ರಶಿರಸಂ ಶ್ವೇತಂ ಪ್ರಣಮಾಮಿ ಪತಂಜಲಿಂ. ಪತಂಜಲಯೋಗಸೂತ್ರಃ ಅಥ ಸಮಾಧಿಪಾದಃ. ಅಥ ಯೋಗ ಅನುಶಾಸನಂ ಅಥ ಯೋಗಾನುಶಾಸನಂ ಯೋಗಃ ಚಿತ್ತ ವೃತ್ತಿ ನಿರೋಧಃ ಯೋಗಶ್ಚಿತ್ತವೃತ್ತಿ ನಿರೋಧಃ. ತದಾ ದ್ರಷ್ಟುಃ ಸ್ವರೂಪೇ ಅವಸ್ಥಾನಂ ತದಾ ದ್ರಷ್ಟಸ್ವರೂಪೇ ಅವಸ್ಥಾನಂ. ವೃತ್ತಿ ಸಾರೂಪ್ಯಂ ಇತರತ್ರ ವೃತ್ತಿ ಸಾರೂಪ್ಯಮಿತರತ್ರ ವೃತ್ತಯಃ ಪಂಚತಯ್ಯಃ ಕ್ಲಿಷ್ಟ ಅಕ್ಲಿಷ್ಟಾಃ. ವೃತ್ತಯಃ ಪಂಚತಯ್ಯಃ ಕ್ಲಿಷ್ಟಾಃ. ಪ್ರಮಾಣ ವಿಪರ್ಯಯ ವಿಕಲ್ಪ ನಿದ್ರಾ ಸ್ಮೃತಯಃ ಪ್ರಮಾಣ ವಿಪರ್ಯಯ ವಿಕಲ್ಪ ನಿದ್ರಾ ಸ್ಮೃತಯಃ. ಪ್ರತ್ಯಕ್ಷ ಅನುಮಾನ ಆಗಮಾಃ ಪ್ರಮಾಣಾನಿ ಪ್ರತ್ಯಕ್ಷಾನುಮಾನಾಗಮಾ ಪ್ರಮಾಣಾನಿ. ವಿಪರ್ಯಯಃ ಮಿಥ್ಯಾ
मिथ्या ज्ञानम् ज्ञानम् अथद् अथद् रूप रूप प्रतिष्ठम् प्रतिष्ठम् विपर्ययो मिथ्या ज्ञानमतद्रूप प्रतिष्ठम् विपर्ययो मिथ्या ज्ञानमतद्रूप प्रतिष्ठम् शब्द शब्द ज्ञान ज्ञान अनुपाति अनुपाति वस्तु वस्तु शून्यः शून्यः विकल्पः विकल्पः शब्दज्ञानानुपादी वस्तु शून्य विकल्पः शब्दज्ञानानुपादी वस्तु शून्य विकल्पः अभाव अभाव प्रत्यय प्रत्यय आलम्बना आलम्बना वृत्तिः वृत्तिः निद्रा निद्रा अभाव प्रत्ययालम्बना वृत्तिर्निद्रा अभाव प्रत्ययालम्बना वृत्तिर्निद्रा अनुभूत अनुभूत विषय विषय असंप्रमोषः असंप्रमोषः स्मृतिः स्मृतिः अनुभूत विषयासंप्रमोषः स्मृतिः अनुभूत विषयासंप्रमोषः स्मृतिः अभ्यास अभ्यास वैराग्याभ्याम् वैराग्याभ्याम् तद् तद् निरोधः निरोधः अभ्यासवैराग्याभ्याम् तन्निरोधः अभ्यासवैराग्याभ्याम् तन्निरोधः तत्र तत्र स्थितौ स्थितौ यत्नः यत्नः अभ्यासः अभ्यासः तत्र स्थितौ यत्नोऽभ्यासः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घ दीर्घ काल काल नैरन्तर्य नैरन्तर्य सत्कार सत्कार असेवितः असेवितः दृढ दृढ भूमिः भूमिः स तु दीर्घकालनैरन्तर्यसत्कारासेविता दृढभूमिः स तु दीर्घकालनैरन्तर्यसत्कारासेविता दृढभूमिः दृष्ट दृष्ट आनुश्रविक आनुश्रविक विषय विषय वितृष्णस्य वितृष्णस्य वशीकार वशीकार संज्ञा संज्ञा वैराग्यम् वैराग्यम् दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम् दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम् तत् तत् परम् परम् पुरुष पुरुष ज्ञातेः ज्ञातेः गुण गुण
वैतृष्णम् वैतृष्णम् तत्परम् पुरुषख्यातेर्गुणवैतृष्ण्यम् तत्परम् पुरुषख्यातेर्गुणवैतृष्ण्यम् वितर्क वितर्क विचार विचार आनन्द आनन्द अस्मिता अस्मिता रूप रूप अनुगमात् अनुगमात् सम्प्रज्ञातः सम्प्रज्ञातः वितर्कविचारानन्दास्मितारूपानुगमात् सम्प्रज्ञातः वितर्कविचारानन्दास्मितारूपानुगमात् सम्प्रज्ञातः विराम विराम प्रत्यय प्रत्यय अभ्यास अभ्यास पूर्वः पूर्वः संस्कार संस्कार शेषः शेषः अन्यः अन्यः विरामप्रत्ययाभ्यासपूर्वः संस्कारशेषोऽन्यः विरामप्रत्ययाभ्यासपूर्वः संस्कारशेषोऽन्यः भव भव प्रत्ययः प्रत्ययः विदेह विदेह प्रकृति प्रकृति लयानाम् लयानाम् भव प्रत्ययो विदेह प्रकृतिलयानाम् भव प्रत्ययो विदेह प्रकृतिलयानाम् श्रद्धा श्रद्धा वीर्य वीर्य स्मृति स्मृति समाधि समाधि प्रज्ञा प्रज्ञा पूर्वक पूर्वक इतरेषाम् इतरेषाम् श्रद्धा वीर्य स्मृति समाधि प्रज्ञा पूर्वक इतरेषाम् श्रद्धा वीर्य स्मृति समाधि प्रज्ञा पूर्वक इतरेषाम् तीव्र तीव्र संवेगानाम् संवेगानाम् आसन्नः आसन्नः तीव्र संवेगानामासन्नः तीव्र संवेगानाम् आसन्नः मृदु मृदु मध्य मध्य अधिमात्रत्वात् अधिमात्रत्वात् ततः ततः अभि अभि विशेषः विशेषः मृदुमध्यादिमात्रात्वात् तथोऽपि विशेषः मृदुमध्यादिमात्रत्वात् तथोऽपि विशेषः ईश्वर ईश्वर प्रणिधानात् प्रणिधानात् वा वा ईश्वर प्रणिधानात् वा ईश्वर प्रणिधानात् वा क्लेश क्लेश कर्म कर्म विपाक विपाक आशयैः आशयैः अपरामृष्टः अपरामृष्टः पुरुष पुरुष विशेष विशेष ईश्वरः
ईश्वरः क्लेशकर्मविपाकाशयैरपरामृष्टः पुरुषविशेष ईश्वरः क्लेशकर्मविपाकाशयैरपरामृष्टः पुरुषविशेष ईश्वरः तत्र तत्र निरतिशयम् सर्व ज्ञात्व बीजम् तत्र निरतिशयम् सर्वज्ञत्वबीजम् तत्र निरतिशयम् सर्वज्ञत्वबीजम् स पूर्वेषाम् अपि गुरुः कालेन अनवच्छेदात् स पूर्वेषामपि गुरुः कालेनानवच्छेदात् स पूर्वेषामपि गुरुः कालेनानवच्छेदात् तस्य वाचकः प्रणवः तस्य वाचकः प्रणवः तद् जपः तद् अर्थ भावनम् तज्जपः तदर्थभावनम् ततः प्रत्यक् चेतना अधिगमाः अपि अंतराय अभावः च ततः प्रत्यक्चेतनादिगमोऽप्यन्तरायाभावश्च ततः प्रत्यक्चेतनादिगमोऽप्यन्तरायाभावश्च व्याधि स्त्यान संशय प्रमाद आलस्य अविरति भ्रान्तिदर्शन अलब्धभूमिकत्व अनवस्थितत्वानि चित्त विक्षेपः ते अंतरायाः व्याधिस्त्यान संशय प्रमादालस्याविरति भ्रान्तिदर्शनालब्धभूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेऽन्तरायाः व्याधिस्त्यान संशय प्रमादालस्याविरति भ्रान्तिदर्शनालब्धभूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेऽन्तरायाः दुःख दौर्मनस्य अंगम् येजयत्व श्वास प्रश्वास विक्षेप सह भुवः दुःख
दुःखदौर्मनस्याङ्गमेजयत्वश्वासप्रश्वासा विक्षेपतः भुवः दुःखदौर्मनस्याङ्गमेजयत्वश्वासप्रश्वासा विक्षेपतः भुवः तद् तद् प्रतिषेध प्रतिषेध अर्थम् अर्थम् एक एक तत्त्व तत्त्व अभ्यासः अभ्यासः तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः मैत्री मैत्री करुणा करुणा मुदित मुदित उपेक्षाणाम् उपेक्षाणाम् सुख सुख दुःख दुःख पुण्य पुण्य अपुण्य अपुण्य विषयाणाम् विषयाणाम् भावनातः भावनातः चित्त चित्त प्रसाधनम् प्रसाधनम् मैत्री करुणा मुदितोपेक्षाणाम् सुखदुःखपुण्यापुण्यविषयाणाम् भावनातश्चित्तप्रसाधनम् मैत्री करुणा मुदितोपेक्षाणाम् सुखदुःखपुण्यापुण्यविषयाणाम् भावनातश्चित्तप्रसाधनम् प्रच्छर्दन प्रच्छर्दन विदारणाभ्याम् विदारणाभ्याम् वा वा प्राणस्य प्राणस्य प्रच्छर्दन विदारणाभ्याम् वा प्राणस्य प्रच्छर्दन विदारणाभ्याम् वा प्राणस्य विषयवती विषयवती वा वा प्रवृत्तिः प्रवृत्तिः उत्पन्न उत्पन्न मनसः मनसः स्थिति स्थिति निबन्धनी निबन्धनी विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धिनी विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धिनी विशोका विशोका वा वा ज्योतिष्मती ज्योतिष्मती विशोका वा ज्योतिष्मती विशोका वा ज्योतिष्मती वीत वीत राग राग विषयम् विषयम् वा वा चित्तम् चित्तम् वीतरागविषयम् वा चित्तम् वीतरागविषयम् वा चित्तम् स्वप्न स्वप्न निद्रा निद्रा ज्ञान ज्ञान आलम्बनम् आलम्बनम् वा वा स्वप्ननिद्रा ज्ञानालम्बनम् वा स्वप्ननिद्रा ज्ञानालम्बनम् वा यथा यथा अभिमत अभिमत ध्यानात् ध्यानात् वा वा यथाभिमत ध्यानात् वा
यथाभिमतध्यानाद्वा परम परम अणु अणु परम परम महत्व महत्व अन्तः अन्तः अस्य अस्य वशीकारः वशीकारः परमाणु परममहत्वान्तस्य वशीकारः परमाणु परममहत्वान्तस्य वशीकारः क्षीण क्षीण वृत्तेः वृत्तेः अभिजातस्य अभिजातस्य इव इव मणेः मणेः गृहीतृ गृहीतृ ग्रहण ग्रहण ग्राह्येषु ग्राह्येषु तद् तद् स्त स्त तद् तद् अंजनता अंजनता समापत्तिः समापत्तिः क्षीणवृत्तेरभिजातस्येव मणेर्गृहीतृग्रहणग्राह्येषु तस्ततदञ्जनता समापत्तिः क्षीणवृत्तेरभिजातस्येव मणेर्गृहीतृग्रहणग्राह्येषु तस्ततदञ्जनता समापत्तिः तत्र तत्र शब्द शब्द अर्थ अर्थ ज्ञान ज्ञान विकल्पैः विकल्पैः संकीर्ण संकीर्ण सवितर्का सवितर्का समापत्तिः समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः संकीर्णा सवितर्का समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः संकीर्णा सवितर्का समापत्तिः स्मृति स्मृति परिशुद्धौ परिशुद्धौ स्वरूप स्वरूप शून्य शून्य इव इव अर्थ अर्थ मात्र मात्र निर्भासा निर्भासा निर्वितर्का निर्वितर्का स्मृतिपरिशुद्धौ स्वरूपशून्येवार्थमात्र निर्बाधा निर्वितर्का स्मृतिपरिशुद्धौ स्वरूपशून्येवार्थमात्र निर्बाधा निर्वितर्का एतया एतया इव इव सविचारा सविचारा निर्विचारा निर्विचारा च च सूक्ष्म सूक्ष्म विषया विषया व्याख्याता व्याख्याता एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता सूक्ष्म सूक्ष्म विषयत्वं विषयत्वं च च अलिंग अलिंग पर्यवसानं पर्यवसानं सूक्ष्म विषयत्वं चालिंग पर्यवसानं सूक्ष्म विषयत्वं चालिंग पर्यवसानं ताः ताः
एव एव सबीजः सबीजः समाधिः समाधिः ता एव सबीजः समाधिः ता एव सबीजः समाधिः निर्विचार निर्विचार वैशारद्ये वैशारद्ये आध्यात्म आध्यात्म प्रधादः प्रधादः निर्विचार वैशाराद्येऽध्यात्म प्रधादः निर्विचार वैशाराद्येऽध्यात्म प्रधादः ऋतं ऋतं भरा भरा तत्र तत्र प्रज्ञा प्रज्ञा ऋतंबरा तत्र प्रज्ञा ऋतंबरा तत्र प्रज्ञा श्रुत श्रुत अनुमान अनुमान प्रज्ञाभ्याम् प्रज्ञाभ्याम् अन्य अन्य विषया विषया विशेष विशेष अर्थत्वात् अर्थत्वात् श्रुतानुमान प्रज्ञाभ्यामन्य विषया विशेषार्थत्वात् श्रुतानुमान प्रज्ञाभ्यामन्य विषया विशेषार्थत्वात् तद् तद् जहः जहः संस्कारः संस्कारः अन्य अन्य संस्कार संस्कार प्रतिबन्धी प्रतिबन्धी तज्जः संस्कारोऽन्यसंस्कार प्रतिबन्धी तज्जः संस्कारोऽन्यसंस्कार प्रतिबन्धी तस्य तस्य अपि अपि निरोधे निरोधे सर्व सर्व निरोधान् निरोधान् निर्बीजः निर्बीजः समाधिः समाधिः तस्यापि निरोधे सर्वनिरोधान् निर्बीजः समाधिः तस्यापि निरोधे सर्वनिरोधान् निर्बीजः समाधिः इति पातञ्जलयोगदर्शने समाधिपादो नाम प्रथमः पादः। श्रीगुरुभ्यो नमः। हरिः ओम्।